ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि। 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 ततो रावणनीतायाः सीतायाः शत्रुकर्षणः। इयेष पदमन्वेष्टुं चारणाचरिते पथि। ततो रावणनीतायाः सीतायाः शत्रुकर्शनः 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 इयेष पदमन्वेष्टुं चारणाचरिते पथि।